भवानी मणिकर्णिका शिवम शिवकरम शांतम शिवात्मानम शिवोत्तमम शिवमार्ग प्रणेतारम प्रणमामि सदाशिवम नमः शिवाभ्याम नमः युगपनाभ्याम परस्पराश्लिष्ट वपुर्धराभ्याम नगेन्द्र कन्या वृषकेतनाभ्याम नमो नमः शंकर पार्वतीभ्याम ध्यानम वंदे शंभुम उमापतिम सुरगुरुम वंदे जगत्कारणम वंदे पन्नगभूषणम मृगधरम वंदे पशूनां पतिम वंदे सूर्यशशांकभग्निनयनम वंदे मुकुंद प्रियम वंदे भक्तजनाश्रयम च वरदम वंदे शिवम शंकरम कृपा समुद्रम सुमुखम त्रिनेत्रम जटाधरम पार्वती वाम भागम सदा शिवम रुद्रम अनंत रूपम चिदंबरेशम हृदि भावयामि नमः शिवाभ्याम नव यौवनाभ्याम परस्पराश्लिष्ट वपुर्धराभ्याम नगेन्द्र कन्या वृषकेतनाभ्याम नमो नमः शंकर पार्वतीभ्याम नमः शिवाय सांबाय सगनाय ससूनवे सनंदिने सगंगाय सवृषाय नमो नमः महादेवं महेशानं महेश्वरं उमापतिं महासेन गुरुं वंदे महाभय निवारणं ऋणरोगादिधारित्र्य पापक्षुदपमृत्यवः भयक्रोधमनक्लेशाः नश्यन्तु मम सर्वदा करशरणकृतं वाकायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्री महादेव शंभो महादेव नमस्तेस्तु मन्मथार्ये नमोस्तु ते अमृतेश नमस्तुभ्यं आश्रितार्थ प्रदायिने वासुदेवः ततः सप्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षि नाम संग्रहमाडितः उपमन्युः ब्रह्म प्रोक्तैः ऋषि प्रोक्तैः वेद वेदांग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि रामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थ साधकैः ऋषिणा तण्डिना भक्त्या कृतैः वेद कृतात्मना यतोक्तैः साधुभिः ज्ञातैः मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम् श्रुतैः सर्वात्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं स्तोत्रं ब्रह्म प्रोक्तैः सनातनम् वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयेनं भवं देवं भक्तस्वं परमेश्वरं तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनं न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित् उक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिमध्यमां तानि गम्यन्तेन सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् कात्स्न्येन माधव किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्ष्ये प्रसादात् तस्य धीमतः अप्राप्यत्तु ततोऽनुज्ञां न शक्यस्तोतुमि
तदामया अनादिनिदलस्याहं जगत्योनिर्महात्मनः नाम्नाम् किञ्चित् समुद्देशं वक्ष्यामि अव्यक्तयोनिनः वरदस्य वरेणस्य विश्वरूपस्य धीमतः शृणु नाम्नाम् जयं कृष्ण यदुक्तं पद्मयोनिना दशनामसहस्राणि यान्याह प्रपितामहः तानि निर्मत्य मनसा दध्नो घृतमिवोद्धृतम् किले सारं यथा हेम पुष्पसारं यथा मधु कृतासारं यथा मण्डं तथैतत्सारमुद्धृतम् सर्वपापहमिदं चतुर्वेदसमन्वितम् प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना मांगल्यं पौष्टिकं चैव रक्षोग्नं पावनं महत् इदं भक्ताय दातव्यं श्रद्धया अनास्तिकाय च नाश्रद्धानरूपाय नास्तिकायाचितात्मने यश्चाभ्यः सूयते देवं कारणात्मानमीश्वरं सकृष्णनरकं याति सह पूर्वै सहात्मजैः इदं ध्यानं इदं योगं इदं ध्येयम् अनुत्तमम् इदं जप्यं इदं ज्ञानं रहस्यमिदमुत्तमम् यं ज्ञात्वा हि अन्तकालेऽपि गच्छेत् परमां गतिं पवित्रं मङ्गलं वेद्यं कल्याणम् इदमुत्तमम् इदं ब्रह्म पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति च एवायम् ईश्वरस्य महात्मनः स्थवराज इति ख्यातो जगति अमरपूजितः ब्रह्मलोकादयं स्वर्गे स्थवराजो अवतारितः यतस्तण्डि पुरा प्राप तेन तण्डिकृताभवत् स्वर्गाश्चैवात्र भूलोकं तण्डिना हि अवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम् तेजसामपि यत्तेजः तपसामपि यत्तपः शान्तानामपि यश्शान्तो द्युतीनामपि याद्युतिः दान्तानामपि यो दान्तो धीमतामपि याचधीः देवानामपि यो देवः ऋषीनामपि यस्तद्ऋषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभाप्रभवतामपि योगिनामपि यो योगी कारणानां च कारणम् यतो लोका सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामिद तेजसः अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामान् अवाप्स्यसि प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वसर्वकरो भवः जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिनाक्षश्च सर्वभूतहरः प्रभुः
वाद्यो महाकर्मा तपस्वी भूत भावनः उन्मत्त वेश प्रच्छन्नः सर्वलोक प्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्ष सोमो नक्षत्र साधकः चंद्र सूर्य शनि केतुर् ग्रहो ग्रहपतिर्वरः आदिरंतो लयः कर्ता मृगबाणार्पणो नगः महातपा घोरतपा अधीनोधीन साधकः संवत्सरकरो मंत्रः प्रमाणं परमं तपः योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकंठ उमापतिः विश्वरूप स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपति दिग्मासाकामयैव च मंत्रवित् परमो मंत्रः सर्वभावकरो हरः कमण्डलुधरो धन्वी बाणहस्तत्कपालवान् अशनीशतत्नी खड्गी पट्टिशीसायुधी महान् सुब्रहस्तस्वरूपश्च तेजस्तेजस्करो निधिः उष्णिषी च सुवक्त्रश्च उदक्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुदीर्थकृष्णगेव च श्रृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपद्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजडी चीरवासाश्च रुद्रसेनापतिर्विभुः नक्तञ्चरोहश्चरश्च तिक्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधान्ता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः कालयोगी महानाथः सर्वकामश्चतुष्पथः निशाचर प्रतिचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरणितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः महाघोरतपशूरो नित्यो नीहो निरालयः सहस्रहस्तो विजयो व्यवसायो ह्यतन्धृतः अधर्षणो धर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तता तेजोपहारी बलः मुदितो ह्यचितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महानरः विश्वक्षेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्चः सहाया कर्मकालविद् विष्णुप्रसादितो यज्ञः समुद्रो बलवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालविद् ज्योतिषामयनं
महामेघ निवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो अतिधूम्रो हुतो हविः प्रजनः शंकरो नित्यं वर्चस्वी धूमकेतनः नीलस्तथांगलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्ति भागश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्धको महाकर्णो महुष्टश्च महाहनुः महानासो महाकम्भुः महाग्रीवश्मशानभाक् महावक्षा महोरस्को ये अन्तरात्मा मृणालयः लम्बनो लम्बितोष्टश्च महामायप्पयोनिधिः महादन्तो महादंश्रो महाजिह्वो महामुखः महानखो महारोमो महाकोशो महाजडः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अथर्वशीर्षसामास्य त्रिकुसहस्रामितेक्षणः यजुः पादभुजो गुह्य प्रकाशो जङ्गमस्तथा अमोघार्थप्रसादश्च अभिगम्यः सुदर्शनः उपकारप्रियः सर्वः कनकः काञ्चनच्चविः नाभिर्नन्दिकरो भावः पुष्करस्तपति स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगुप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिजेवितः आश्रमस्तक्रियावस्थो विश्वकर्ममतिर्वरः विशालशाकसाम्रोष्टो अम्बुजालस्सुनिश्चलः कपिलः कपिशशुक्ल आयुश्चैव परोपरः गन्धर्वो हि अतिथिस्ताक्ष्यः सुविज्ञेयः सुशारदः परश्वतायुधो देव अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो हि अनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञारिः स कामारिर्महादंश्रो महायुधः बहुधा निन्दितः शर्वः शङ्करः शङ्करोदनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुध्न्यो निलाभश्च चेकितानो हविस्तथा अजैकपाचः कापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुरर्यमासविता रविः उशङ्गुश्च विधाता च मान्धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो निलो नलः बलवांशोपशान्तश्च पुराणपुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः
सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेव सुखासक्त सदसत् सर्वरत्नविद् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः मणिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः सारग्रीवो महाजत्रुरलोलश्च महूषदः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्र सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्तालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सुभवनः भूतालयो भूतपतिरहोरात्रम् अनिन्दितः बाधिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो अश्वो भोजनप्राणधारणः धृतिमान् मदिमान् दक्षः सत्कृतश्च युगाधिपः गोपालो गोपतिग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च ददा गुहापालप्रवेशिनां प्रकृष्टारिर्महाहर्षो चितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपःशक्तो रतिर्नरः महागीतो महानृत्यो अप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आवेशः सर्वगन्धसुखावहः तोरणस्तारणो वातपरिधिपति खेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्य आत्मसहायश्च देवासुरपतिपतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आशाधश्च शुशाधश्च ध्रुवो तत्हरिणोहरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापतः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रतयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रसुभाक्षो बहुकर्कशः रत्नप्रभूतो रत्नाङ्गो महार्णवनिपानविद् मूलं विशालोऽयमृतो व्यक्ताव्यक्तस्तभोनिधिः आरोहणो अधिरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागः नो वदः न्यायनिर्वपनपादपण्डितो यजनोपमः बहुमालो महामालः शशिहरिसुलोचनः विस्तारो लवणकूपस्त्रियुगः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जडाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सह निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवानुत्थानः सर्वकर्मणां मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालकरस्ताली ऊर्ध्वसंहननो महान् क्षत्रं सुक्षत्रो विख्यातो लोकः सर्वाश्रयक्रमः मुण्डो विरूपो विकृतो तण्डी कुण्डी विकुर्वनः हर्यक्षकबुभो वज्री शतजिह्वः सहस्रपाद् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिगुणमन्त्रः कनिष्ठ कृष्णपिङ्गलः ब्रह्मदण्ड विनिर्माता शतक्दीपाश शक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजा स्वयं भुवः ऊर्ध्वगात्मा पशुपतिर्वातरम्हा मनोजवः चन्दनी पद्मनालाग्रसुरभ्युत्तरणो नरः कर्णिकारमहासग्मी नीलमौलिप्पिनाकधृत् उमापतिरुमाकान्तो जाह्नवी ध्रुगुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्मनः
महाप्रसादो दमन शत्रु हाश्वेद पिंगल पीतात्मा परमात्मा च प्रगतात्मा प्रधान धृत सर्व पार्श्व मुखस्त्रक्ष्यो धर्म साधारणो वर चरा चरात्मा सूक्ष्मात्मा अमृतो गो वृषेश्वर साध्य शिल्वसुरादित्यो विवस्वान् सवितामृत व्यास सर्गस्व संक्षेपो विस्तर पर्ययो नरः ऋतु संवत्सरो मास पक्ष संख्या समापनः कलाकास्थालवा मात्रा मुहूर्ताः क्षपाक्षणाः कश्वक्षेत्रं प्रजाबीजं लिंगमाद्यं तु निर्गमः सदसद्व्यक्तं अव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणं ख्लादनश्चैव ब्रह्मलोक परागतिः देवासुर विनिर्माता देवासुर परायणः देवासुर गुरुर्देवो देवासुर नमस्कृतः देवासुर महामात्रो देवासुर गुणाश्रयः देवासुर गणाध्यक्षो देवासुर गणाग्रणीः देवादिदेवो देवर्षिर्देवासुर वरप्रदः देवासुरेश्वरो विश्वो देवासुर महेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसंभवः उद्भित्रि विक्रमो वैद्यो विरजो नीरजो मरः ईड्यो हस्तीश्वरो व्याघ्रो देवर्सिंहो नरर्षभः विबुधो ग्रवर सूक्ष्म सर्वदेवस्तपोमयः सुयुक्त शोभनो वत्श्री प्रासाणां प्रभव व्ययः मुहक्कान्तो निज सर्ग पवित्रं सर्वपावनः श्रृंगी श्रृंग प्रियो बभ्रु राजराजो निरामयः अभिराम सुरगणो विराम सर्वसाधनः ललाताक्षो विश्वदेवो हरिणो ब्रह्म वर्चसः स्थावराणां पतिश्चैव नियमेन्द्रिय वर्धनः सिद्धार्थ सिद्ध भूतार्थो अचिन्त्य सत्यव्रत शुचिः व्रताधिप परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्त तेजश्च श्रीमान् श्रीवर्धनो जगत् महते देवाय नमः।